अस्तु अन्यः मङ्गलाचरणं कुर्मः। ॐ विश्वानां देव सवितर्तुरितानि परासुव यद्भद्रं तन्न आसुव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् मुनित्रयं नमस्कृत्य तदुक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते स्तोत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवन् तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरान् पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः नमः पाणिनिकात्यायनपतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र अष्टचत्वारिंशः पाठः प्रवृत्तः अभूत्। अस्मिन् पाठे तत्र वयं सर्वादौ तावत् आशिते भुवः करणभावयोः इति सूत्रं तत्र पठितवन्तः। तत्र आशितशब्दे उपपदे भूधातोः खच् इति प्रत्ययः करणार्थे भावार्थे च भवति इति सूत्रस्य अर्थः दृष्टः। ततः आशितो भवति अनेन आशितं भवः सः ओदनः इति करणार्थे आशितं भवः इति प्रयोगः साधितः। भावार्थे तावत् आशितस्य भवनम् आशितं भवः इति भावार्थे खच् प्रत्ययान्तं च उदाहरणं साधितम्। आम् ततः अग्रिमं सूत्रम् अस्माभिः पठ्यमानम् अस्ति। संज्ञायां भर्तृवृजिधारिसहितपिदमः इति। संज्ञायां गम्यमानायां कर्मण्युपपदे भृतृवृजिधारि सह तपदं सहितपिदम् अत्र इकानिर्देशधातूनां कृतः वर्तते। ततः खच् इति प्रत्ययः भवति इति सूत्रस्य अर्थः अस्माभिः दृष्टः। तदनन्तरम् अत्र कानिचन उदाहरणानि साधितानि कानिचन तु साधनीयानि सन्ति। अतः तत्र विश्वं बिभर्ति इति विश्वंभरः इति एकं तत्र उदाहरणं साधितम् अस्माभिः। विश्व इति कर्मण्युपपदे भृधातुः भ्रिय तत्र पोषणार्थकः यः धातुः तस्मात् भरणार्थकः धातुः तस्मात् खच् प्रत्ययं धातोः गुणं मुमागमं च कृत्वा विश्वंभरः इति रूपं साधितम्। खजन्तः इति कारणात् स्त्रीलिङ्गे तु अदन्तलक्षणः टाप् एव भवति। अतः विश्वंभरा इत्यपि तत्र रूपं साधितम्। तदनन्तरं तत्र उदाहरणं साधितं रथं साम इति। किञ्च अत्र रथेन तरति इति केवलं व्युत्पत्तिप्रदर्शनम् एव अस्ति। अस्याः व्युत्पत्तेः ये अवयवाः सन्ति तेषाम् अवयवानां यः अर्थः सन्ति तस्य यः अर्थः अस्ति तान् तेषाम् अर्थः तु अत्र न स्वीक्रियते, नाम अर्थानुगमः अत्र न भवति। यतः रथन्तरमिति सामविशेषस्य नाम वर्तते। तत्र रथ शब्दार्थो वा अथवा तत्र तरणार्थो वा नाम तृप्लवनसन्तरणयोः इति यः धातुः तस्य तरणार्थो वा अत्र नैव गृह्यते इति
तत्र उक्तम् अस्मिन् विषये च विस्तरेण अस्माभिरपि प्रतिपादितम्। एतावान् विषयः गते पाठे पठितः आसीत्। एषः नव अष्टाचत्वारिंशः पाठः। इदानीं तावत् अस्माकं क्रमे नवचत्वारिंशः अथवा एकोनपञ्चाशः अथवा एकोनपञ्चाशत्तमः पाठः आरब्धः भवति। गतपाठमादाय भवतां यदि कोऽपि प्रश्नः तर्हि भवन्तः प्रष्टुमर्हन्ति। अन्यथा वयमधुना सूत्रस्य अग्रिमम् उदाहरणं पुरस्कृत्य विचारयामः। तत्र उदाहरणमस्ति अग्रे पतिं वरा कन्या इति। यतोहि तत्र सूत्रे सूत्रे नाम संज्ञायां भृतृ इत्यादि सूत्रे अग्रिमः धातुः भवति वृ इति धातुः। वृ धातुः वर्णे इति अर्थे भवति, वर्णार्थकः भवति। अतः तत्र पत्युः वर्णं करोति या कन्या, पतिं वृणुते या कन्या सा पतिं वरा कन्या भवति। अतः पति इति कर्मण्युपपदे वृधातोः तत्र संज्ञायां भृतृजीवा धारी सहितविदमः इति सूत्रेण खच् इति प्रत्ययः भवति। पति वृ खच् खचः अवशिष्यते। प्रति वृ अ धातोः तदेव पूर्ववत् गुणः पतिवर अपतिवर मुमागमः भवति। पतिम वर मकारस्य अनुस्वारः भवति पतिं वर। ततः अत्र अजाद्यतष्टाप् इत्यनेन सूत्रेण अ, टाप् इति प्रत्ययः भवति, तस्य आ इति अवशिष्यते। पतिं वरा इति रूपं सिद्धं भवति। पतिं वृणुते इति अस्य अर्थः अथवा लौकिकविग्रहः भवति इति अत्र अवगन्तव्यम्। ततः अग्रिमः धातुः अस्ति सूत्रे जी इति धातुः। तत्र उदाह्रियते शत्रुञ्जयः हस्ति इति। तत्र शत्रुं जयति इति विग्रहः भवति। नाम सेनायां तादृशः एकः विशालकायः गजः पुरतश्चाल्यते, यः स्वपादस्य अधः एव तत्र शत्रुपक्षीयान् सैनिकान् विमर्द्य मारयति। अतः तादृशः हस्ती शत्रुञ्जयः भवितुमर्हति, अथवा यः कोऽपि शत्रूणाम् उपरि विजयं स्थापयति सः यः कोऽपि शत्रुञ्जयः भवितुमर्हति। तत्र शत्रुञ्जयति विग्रहे शत्रु इति कर्मण्युपपदे जि धातोः संज्ञायां भृतृवृजिधारि सहितविदमः इति सूत्रेण खच प्रत्ययः तस्य अवशिष्यते। शत्रून् शत्रु जि खच खचः अवशिष्यते। ततः धातोः गुणः सार्वधातुकारधातुकयोः इत्यनेन शत्रु जे अ ततः अयादेशे सति शत्रु जय शत्रुजया मुमागमः अनुस्वारः परसवर्णत्वेन ञकारः शत्रुञ्जयः विभक्तिकार्ये कृते शत्रुञ्जयः इति रूपं सिद्धं भवति इति अत्र विशेषः। अग्रिमः धातुः अस्ति धारि इति। धृङ् धारणे इति कश्चन धातुः। सः धातुः अत्र णिजन्तपरतया गृहीतः भवति। तत्र भ्वादिगणे एषः धृञधारण इति धातुः पठ्यते। अ, तत्र चेत् अत्र धरति धरतः धरन्ति इत्यादीनि रूपाणि भवन्ति। णिचि चेत् धारयति धारयतः धारयन्ति इत्यादीनि रूपाणि भवन्ति।
अ, आ, तर्हि अत्र उदाहरणं प्रदत्तं वर्तते युगन्धरः पर्वतः इति। तर्हि अत्र तदेव युगन्धारयति इति एवम् अस्य अ, लौकिकः विग्रहः उच्यते। तर्हि युगन्धारयति इति लौकिके विग्रहे, युग अम् इति कर्मण्युपपदे, ततः युग अम् इति अलौकिके विग्रहे संज्ञायां तृवृजिधारि इति सूत्रेण अ, तत्र खच् प्रत्ययः भवति, परन्तु अत्र इदं स्मर्तव्यम्। धृधातुः णिजन्तः अस्ति, अतः हेतुमण् णिच् इत्यनेन णिचं कृत्वा धातोः ऋवर्णस्य वृद्धिः भवति अचोण्यणिति इत्यनेन धार इ धारि इति जायते, अतः स्थितिः भवति योग अम् धारि खच्, खचः अवशिष्यते। ततः तत्र एकं सूत्रं पूर्वम् अस्माभिः पठितमासीत्, खचि ह्रस्वः, तेन सूत्रेण धारि इत्यत्र उपधा तत्र धारि इत्यत्र अचुण्यणिति इति वृद्ध्या यः आकारः लब्धः, धकारोत्तरवर्ती आकारः, तस्य आकारस्य ह्रस्वः खचि ह्रस्वः इत्यनेन सूत्रेण क्रियते। तर्हि युग अम् धरि खच् णिरिणिति इत्यनेन णिचः अपि लोपः भवति, सुबोधातु प्रातिपदिक इत्यनेन सुब्लुक् अपि भवति। योग धर् आ मेलयामः चेत् युग युगधर, ततः मुमागमः, अनुस्वारः, परसवर्णः नकारः, युगन्धरः इति रूपं सिद्धं भवति। योगशब्दस्य बहवः अर्थाः भवन्ति। न तादृशः एषः पर्वतः अस्ति, समग्रे अपि युगे एषः दृष्टः, यथा मैनाकपर्वतः, कैलासपर्वतः, विन्ध्याचलपर्वतः, विन्ध्याचलः इति एतादृशाः पर्वताः, ये नाम युगानि यावत् यः कालः अस्ति तं तादृशं कालं तत्र धृत्वा तिष्ठन्ति, तथा ते चिरस्थायिनः पर्वताः भवन्ति इति अर्थे तत्र प्रयोगः अवगन्तव्यः। योगशब्दस्य अन्यः अर्थः अपि स्वीकर्तुं शक्यते, यदि अन्यम् अर्थं पुरस्कृत्यापि सङ्गतिः भवति अर्थस्य, तर्हि अन्यार्थस्वीकारेपि नास्ति तत्र दोषः। एवं युगन्धरः इति प्रयोगः अत्र साध्यते, मन्ये भवताम् अवगमनं जातं स्यात्। अग्रिमं धातुं पश्यामः, सहि इका निर्दिष्टः अस्ति सूत्रे एषः धातुः, शः मर्षणे इति एषः तत्र धातुः भवति, शोपदेशः, धात्वादेशः सः इत्यनेन शकारस्य सकारः भवति। उदाहरणमत्र साध्यते, शत्रुं सहः, शत्रून् सहते इति। शत्रूणाम् आक्रमणं वा भवतु, तैः प्रदत्तः क्लेशः वा भवतु, पीडाः वा भवन्तु, तान् सहते यः, सः शत्रुं सहः भवति। तर्हि शत्रु इति कर्म उपपदे सः धातोः संज्ञायां तृवृजिधारि सहि इति इत्यादि सूत्रद्वारा खच् प्रत्ययः भवति। शत्रु सः अपूर्वदेव मुमागमः, अनुस्वारः, शत्रु विभक्तिकार्यञ्च भवति, ततः शत्रुं सहः इति प्रयोगः सिद्धः भवति। अग्रिमः धातुः वर्तते सूत्रे तप्, तपि इति। तदर्थम् अत्र उदाहरणं, तत्सम्बद्धम् उदाहरणं प्रदत्तं वर्तते, शत्रुं तपः इति। तत्र शत्रुं तपति, शत्रुं तपति, तेषां सन्तापम् उत्पादयति यः, सः शत्रुं तपः भवति। अत्रापि तर्हि शत्रु इति कर्मण्युपपदे संज्ञायां भृतृवृजिधारि सहि तपि इत्यादि सूत्रद्वारा तत्र खच् प्रत्ययः भवति, सर्वाणि कार्याणि पूर्वदेव भवन्ति। शत्रुतप इति अकारान्ते तप इति शब्दे खिदन्ते परतः अरुर्दुषदजन्तस्य मम इत्यनेन ममागमः भवति। मकारस्य अनुस्वारः, तस्य परसवर्णः, शत्रुं तप इति जाते विभक्तिकार्ये च कृते शत्रुं तपः इति उदाहरणं सिद्धं भवति।
सूत्रे अन्तिमः धातुः भवति दम्। अपि च तप् धातुः सन्तापार्थकः। अधुना एष दम् धातुः यः अस्ति सः उपशमार्थः वर्तते। दमु उपशमे इति। तर्हि तत्र अरिन्दमति इति विग्रहः अरिन्दमः इत्यस्य पदस्य क्रियते। अ, तत्र अ, अरीन् दमति नाम तत्र अरीन् दमति इति विग्रहे अरि इति कर्मण्युपपदे दम् धातोः खच् प्रत्ययः भवति। तस्य अवशिष्यते। अरिशब्दस्य मुमागमः अनुस्वारः परसवर्णः विभक्तिकार्यं च सर्वम् इत्यादिकं कृत्वा अरिन्दमः इति प्रयोगः सिद्धः भवति इति। इति अस्ति अत्र विषयः। अ, इमानि उदाहरणानि मन्ये अवगतानि स्युः। अत्र कश्चन सिद्धान्तविशेषः उच्यमानः वर्तते। किं कथयति एकवारं मूलं पठामः। दमिः शमनायान् नाम तद् शमनम् अथवा उपशमनम् अथवा प्रशमनं किमपि। अ, दम् धातुः शमनार्थे अस्ति तेन सकर्मकः इत्युक्तम्। हम्म, नाम कर्मण्युपपदे तत्र भवति इति भावः। ततः हम्म, हम्म, हा, प्रकृते दम् यः धातुः अस्ति खलु दम उपशमे सः मूलतः अपि प्रायः सकर्मकः। आम् सकर्मकः एव अस्ति सत्यम्। अस्तु अग्रे किं कथयति मतान्तरे तु अन्तर्भावित ण्यर्थोऽत्र दमिः इति। नाम दम् धातु सकर्मकः। तर्हि अरीन् अरीन् दमति इति विग्रहे अत एव तत्र कर्म उपपदम् उपस्थितं भवति खलु यदा दम् धातु सकर्मकः वर्तते। नाम ये शत्रवः सन्ति तेषां शत्रूणां शमनं करोति। तेषां अ, पराजयद्वारा वा तेषां हननद्वारा वा शमनं करोति इति यः सः अरिन्दमः भवति इति अत्र उच्यते। मतान्तरे तु नाम केचन अन्ये अत्र अन्तर्भावितृण्यर्थतां स्वीकुर्वन्ति। नाम अत्र णिच् नास्ति परन्तु धातौ एव तत्र अन्तर्भावितः ण्यर्थः कश्चन वर्तते इति। तत्र अरिन्दमति इत्यनेन अर्थः ग्राह्यः तर्हि अरिणां दमनं कारयति। अरिणाम् अथवा अरीन् दमयति इति णिजर्थः अत्र ग्राह्यः परन्तु णिच् न श्रूयते। अतः एव णिच् न श्रूयते परन्तु णिचः अर्थः यत्र धातौ सन्निहितः भवति तादृशः धातुः अन्तर्भावितः णिजर्थः अथवा अन्तर्भावितण्यर्थः उच्यते। एषः विषयः अस्माकं कृते नूतनः नास्ति। शर्धञ्जहाः माषाः इति पूर्वं अस्माभिः यदा सः प्रयोगः साधितः आसीत् तदा धातवः कथम् अन्तर्भावितण्यर्थाः प्रयुज्यन्ते तत्र वाङ्मये इति तत्र अस्माभिः दृष्टम् आसीत्। अतः अत्र यः विचारः अस्ति तस्मिन् विचारे किमपि नास्ति। साक्षात् दमधातुं सकर्मकम् अत्र स्वीकृत्य अरिन्दमति इति अरिन्दमः इति रूपं साध्यते। केचन अत्र तु सकर्मकात् दम् धातोः अण्यर्थं मन्वते नाम अरीणां दमनं शमनं कारयति इति भावः। तान् तथा नियन्त्रणे स्थापयति तेषु तथा अधिकारं सम्पादयति अथवा तथा रणनीतिं करोति येन ते शत्रवः स्वयमेव आत्मनः दमनं कुर्वन्ति। अतः एषः तु कश्चन अ, तत्र पूर्वपक्षी नाम शत्रूणाम् उपरि यः विजयम् अथवा दमनं अ, कर्तुकामः भवति सः तु कारयति इति अपि अत्र अर्थः
अर्थभेदे मतद्वयम् अर्थस्वीकारे मतद्वयम् अस्ति अर्थे भेदश्च एतावानेव यत् एके नाम केचन जनाः तत्र दमधातुं शुद्धमेव स्वीकुर्वन्ति केचन तु ण्यन्तं नाम धातुः शुद्ध एव मूलधातुरेव परन्तु तत्र निजर्थः अन्तर्भावितः अन्तर्भूतः वर्तते इति च केचन प्रतिपादयन्ति इति एषः अत्र कश्चन विचारः अस्ति मन्ये अयं विचारः भवद्भिः अवगतः स्यात् मन्यः अवगतः यदि तर्हि वयम् अग्रिमं सूत्रं प्रति गच्छामः कश्चन प्रश्नः यदि प्रष्टुं शक्यते अस्तु नमस्कारं नमस्कारं महोदय। आम् श्रूयते वा? आम् श्रूयते तत्र तत्र दम् धातु उपशमने उपशमे अर्थे अस्ति किल? आम् शमनाय इति किमर्थमुक्तं? शमनाय इति किमर्थमुक्तं? दमी शमनायम् शमनायाम् शमना शमनायां किमर्थम् उक्तं? तत्र उपशमने ओके, दमी इति निजन्तं प्रयोगः अस्ति वा तस्मात् वा? हा तथापि सामान्यतया केचन ल्युडन्तप्रयोगाः स्त्रीलिङ्गे अपि व्यवह्रियन्ते यथा धारणा इति अस्ति सत्यं। ण्या युज् ण्यन्ताः धातवः स्त्रियाम् अपि प्रयुज्यन्ते केचन अण्यन्ताः धातवः अपि स्त्रियां प्रयुज्यन्ते अतः दमि दमु दमु शमने अथवा दमु उपशमने इति दृश्यते धातुपाठे हा, सामान्यतया अर्थकथनं कृतमस्ति स्त्रीलिङ्गे तावदेव शमनायाम् इति उक्तम् शमनायाम् इति लतायां यथा रूपं भवति तथा तावत् सत्यं, परन्तु सर्वदा तत्र सप्तमी विभक्त्यामेव प्रयोगः दृश्यते। हा, आम् सत्तायां एवं तत्रापि तद्वत् स्त्रीलिङ्गे अस्ति। हा, तद्वत्। अपि च द्वितीयः प्रश्नः अस्ति, आ, रथन्तरं रथन्तरं साम इति आ, विग्रहवाक्ये रथन्तर तत्र इह रथेन तरति इति व्युत्पत्तिमात्रम्। एतत् वाक्यं सम्यक् न अवगतम्। एकवारं पुनः वदति वा तत्र? नाम रथेन तरति इति विग्रहे अस्माभिः रथन्तरः इति प्रयोगः साधितः खलु रथन्तरम् इति साधितं खलु रथ इति सत्यं सत्यं सत्यं। करणोपपदे सति तृधातोः खच् प्रत्ययं धातोः गुणम् आगमं च कृत्वा सर्वं तर्हि तत्र साम वेदस्य कश्चन भागविशेषः अस्ति मन्त्रसमूहविशेषः अस्ति यस्य नाम रथन्तरम् इति भवति तत्र एषा व्युत्पत्तिः न सङ्गच्छते नाम एषा व्युत्पत्तिः तत्र अन्वर्थतां न प्राप्नोति यतः सामवेदस्य केचन ये मन्त्राः सन्ति येषां नाम रथन्तरम् अस्ति ते रथं स्वीकृत्य तरणं कुर्वन्ति इति तु नास्ति खलु इति तु कुत्रापि सम्भवः अपि नास्ति न च तथा प्रसङ्गः अस्ति तथापि एवं व्युत्पत्तिः यत्र प्रदर्श्यते केवलं शब्दस्य साधनाय अतः अवयवार्थानुगमः अर्थात् तत्र रथशब्दस्य यः अर्थः नाम रथन्तरमिति समस्तपदस्य ये अवयवाः सन्ति के सन्ति रथः अस्ति तृधातुः अस्ति खच प्रत्ययः अस्ति एतेषां सर्वेषामपि अवयवानां रथ इत्येतस्य तृधातोः खच प्रत्ययस्य च अर्थः अत्र न गृह्यते इति भावः अवगतं। सामवेदस्य मन्त्रः अस्ति, कश्चित् मन्त्रः अस्ति इति वदति आम् किल? आम् अस्तु अस्तु, अत एव अवगतं। तत्र हम्म। बहवः शब्दाः तादृशाः भवन्ति संज्ञाशब्दाः यत्र व्युत्पत्तिः प्रकृतिप्रत्ययविभागः केवलं प्रदर्श्यते परन्तु तयोः प्रकृतिप्रत्ययोः यः अर्थः सः तत्र न विवक्षितः किल हा तत्र? सः तत्र न अनुगच्छति समीचीनं, धन्यवादः। अस्मिन् विषये गते पाठेऽपि विस्तरेण चर्चितमासीत् अवगतं चेत् उत्तमं गतपाठस्य अन्ते 15 निमेषाः यदि श्रूयन्ते इतोपि स्पष्टतरः विषयः भविष्यति अस्तु शृणोमि महोदय, धन्यवादः। अस्तु ततः अग्रिमम् एकम् इतोपि सूत्रं पठामः गमश्च इति गमश्च इत्यत्र गमः इति पञ्चम्यन्तं भवति च इति
अव्ययपदं भवति। तत्र सुतङ्गमः, क्षन्तव्य आदौ सूत्रस्य अर्थं कुर्मः। गमः इति नाम अत्र एतत् सूत्रं प्रति संज्ञायां भ्रूतृवृजिधारिसहितविदमः इति सूत्रात् संज्ञायाम् इत्यनुवर्तते। तथा कर्मण्यण् सुपिस्थः, सुपिस्थ इत्यतः सुपि, कर्मण्यण् इत्यतः कर्मणि, प्रियवशेपदः खच् इत्यतः खच्, धातोः प्रत्ययः परश्च इति अधिकाराः अत्र सम्बद्धाः भवन्ति। सूत्रस्य अर्थः अस्माभिः स्वयमेव करणीयः। सुबन्ते कर्मण्युपपदे गम धातोः खचिति प्रत्ययः भवति संज्ञायां गम्यमानायाम् इति। तत्र उदाहरणं सुतङ्गमः इति साध्यते। तत्र आम्, सुतं गच्छति इति लौकिकविग्रहः भवति। पुत्रस्य सविधे यः गच्छति सः सुतङ्गमः भवति। सुतः नाम पुत्रः। तर्हि तत्र सुत इति कर्मण्युपपदे गम धातोः खच् प्रत्ययः भवति। ततः तत्र सुत गम अ, सुतगम, पूर्वदेव मुमागमः भवति। सुतङ्गम मकारस्य अनुस्वारः परसवर्णत्वेन ङकारः, सुतङ्गम इति रूपं सिद्धं भवति। एवञ्च एषः प्रयोगः एवं प्रकारेण तत्र अवगन्तव्यः। तस्य संज्ञाया काचित् संज्ञा एषः अस्ति, अतः एवं सिद्ध्यति। तस्य अर्थः किम् अस्ति महोदय? कः अस्ति अर्थः? कः अस्ति अर्थात् व्युत्पत्तिलब्धः अर्थः तु एषः एव, यत् सुतं गच्छति, स्वपुत्रं प्रति गच्छति यः सः सुतङ्गमः भवति। परन्तु कस्यचित् संज्ञा अस्ति एषा। एवं वा? अस्तु। हा। अ, तत्र संज्ञा इदानीं कस्य स्यात् इति तु इति तु द्रष्टव्यं। कस्य स्यात् इति एव तत्र चिन्ता हा, अस्ति। कस्य? सुतङ्गशब्दः एकः नारिकेलवृक्षार्थे अपि श्रूयते, परन्तु सुतङ्गमः इति शब्दः कस्य संज्ञा स्यात् इति तु चिन्तनीयमस्ति, मन्ये द्रष्टव्यम्। व्याख्यातारः अपि अत्र तथा विशेषेण किमपि न कथयन्ति। गमश्च संज्ञायां खयति शेषः तावदेव समाप्तम्। तत्त्वबोधिन्यामपि अस्तु, पूर्वसूत्रे एव गमिनेन उत्तरसूत्रे अस्तु, अत्र तु भिन्नः विचारः मा भूदिति अग्रे किं कथयति क्षणम्। तत्त्वबोधिन्याम् इतोपि किमपि नास्ति। अस्तु, त्रिकाशिकायाम् एकवारं द्रष्टुं शक्नुमः वै। गमश्च नारिकेलवृक्षस्य कथम् अर्थः सङ्गच्छते? तत्र सुतङ्गं अर्थः सङ्गमनीयः इति नास्ति, यथा पूर्वं संज्ञाशब्दः अस्ति वा इति? रथन्तरम् इत्यत्र यथा चिन्तितम्। सत्यं, संज्ञाशब्दः अस्ति इति इति, वदति। परन्तु तत्तु सामान्यतया कोशे दृष्टम्। अत्र काशिकायां गते गमेर्धातुः खच् वर्तते, सुतङ्गमो नाम, नाम कश्चन सुतङ्गमः अस्ति यस्य पुत्रः सौतङ्गमिः। अच्छा, एषः तर्हि द्रष्टुं शक्यते अस्माभिः कोशे, सौतङ्गमिः। ततः किञ्चित् क्लू लभ्येत। सौ न, सौत्रामणि नास्ति अत्रापि। अमरकोशे स्यात् वा न स्यात्, तर्हि एकं ट्रै कुरु। तत्रापि नास्ति। अस्तु, तर्हि कश्चन अस्ति यस्य प्रसिद्ध प्रसिद्धः काचित् संज्ञा सुत नाम सौतङ्गमिः, तस्य पुत्रः। अत्र पश्यामः, यस्य सौतङ्गमिः पुत्रः। अस्तु, पुत्रस्य सौतङ्गमिति पितुः सुतङ्गमसंज्ञा। अस्तु, अस्ति तु अस्ति, परन्तु कश्चन
वेदे वा अन्यत्र वा प्रसिद्धः स्यात् कोऽपि, अहम् अस्य विषये तथा तावत् न जानामि। भवतु। चिन्ता मास्तु महोदय। हाँ, तदर्थं तद् इतिहासे कदाचित् वयं पठामः यदि तदा स्पष्टता तत्रापि लभ्येत, परन्तु इतिहासः विशालः, कदाचित् आगच्छेत् प्रसङ्गः। एवम् अत्र वर्तते। अग्रे पठामः वा पर्याप्तं वा? हरिः ओम्। भवतः इच्छा महोदय। कष् प्रत्ययस्य अन्तिमं सूत्रं गमश्य इति तु अभवत् अधुनैव। आम्। ड प्रत्ययः अग्रिमसप्ताहात् आरम्भं कर्तुं शक्नोति वा? अस्तु, तर्हि इतः अग्रिमसप्ताहे रक्ष्यामः। कच् प्रत्ययेषु तत्र सप्त अष्टसूत्राणि सन्ति वा? आम्। न, दशसूत्राणि सन्ति महोदय। प्रियवश एकवारं पारायणमपि करोति वा महोदय? तत्र दशसूत्राणां पारायणमपि करोति तत्र। अवश्यम्। अधुना करणीयं वा? हा, अधुना एव करोतु महोदय। अन्तिमम् एकवारं तत्र आम्। अस्माकमपि कुतः रब्धमासीत्? प्रियवशे वदः खच्। प्रियवशेः वदः कच्। प्रियवशे वदः खच्। द्विषत्परयोस्तापेः वाचि यमो व्रते पूः सर्वयोर्दारिसहोः सर्वकूलाभ्रकरीषेषु कषः मेघर्तिभयेषु कृञः क्षेमप्रिय क्षेमप्रियमद्रेण च आशिते भुवः कर्णभावयोः संज्ञायां भृतृवृजिधारिसहितपिदमः कमश्च इति। अस्तु, धन्यवादः महोदय। अस्तु, तर्हि इतः अग्रे अग्रिमपाठे पठिष्यामः। अत्र सुचित्रावर्या तु पूर्वं कक्षाम् आगच्छति स्म मध्ये मध्ये, अतः कदाचित् परिचयः जातः आसीत्, विस्मरामि। महोदय कुतः भवति? अस्तु, सा न शृणोति। कश्चन महोदय ASK4 इति नाम्ना अत्र युक्तः अस्ति, युक्ता वा अस्ति। महोदय भवान् भवतः परिचयं वक्तुं शक्नोति यदि शृणोति माम्? एवमेव अरिपिर्ला राज्यलक्ष्मीवर्या काचित् वर्तते महोदय। आं महोदय, नमस्कारं महोदय। भवती परिचयं वक्तुं शक्नोति? मम नाम राज्यलक्ष्मी। हा, गुण्टूर् मध्ये अस्मि। गुण्टूरु मध्ये। एवं भवती अद्य प्रथमतया कक्षाम् आगता अत्र? आं महोदय। अस्तु अस्तु, कृदन्तं पठितुम् इच्छति इति कारणम्। अस्तु, स्वागतम्। अन्येपि अस्माकं परिचये यदि केऽपि सन्ति तानपि अस्याः कक्षायाः विषये सूचयितुं प्रभवन्ति। अस्तु, समीचीनं। तर्हि अद्य मङ्गलाचरणं वयं कुर्मः। ॐ विश्वानि देव सवितर्दुर्गानि परासुव यद्भद्रं तन्न आसुव श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिरहरदिवन्तोऽष्टूयमानोऽप्यगुणो विभ्रुविजयतेतराम् पूर्वार्धे कथिता स्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्य अस्य अस्माकं क्रमे एषः नवचत्वारिंशः पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं सूत्रमादाय उपस्थितः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः नमः। शुभदिनम्।